श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्यस्यां मालिकायाम् अत्र विद्यते अद्यतनः श्लोकः। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। एतस्य श्लोकस्य पदच्छेदः एवं भवेत्। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यः च राहवे केतवे नमः। अस्य श्लोकस्य अन्वयः एवं भवेत्। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यः च राहवे केतवे नमः। विश्वे नवग्रहरूपेण पूज्याः भवन्ति एतेषां प्रणामं वयम् एतेन श्लोकेन कुर्मः। प्रप्रथमं सूर्याय नमः, चन्द्राय नमः, मङ्गलाय नमः, बुधाय नमः, गुरवे नमः, शुक्राय नमः, शनैश्चराय नमः अथवा शनये नमः, राहवे नमः, केतवे नमः इति नवग्रहाणां स्मरणं वयं प्रतिदिनं कुर्मः। एते अस्माकं जीवने सदापि उत्तमफलं यच्छन्तु इति अत्र प्रार्थनां कुर्मः। अयञ्च श्लोकः अनुष्टुप् छन्दसि विद्यते। एकवारं गायाम, प्रयत्नं करवाम। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। एतस्य श्लोकस्य अभ्यासं कुर्वन्तु। पुनः अन्यं श्लोकं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं धन्यवादः।